अथ श्रीमद् आनन्दवर्धनाचार्य प्रणीतो ध्वन्यालोकः प्रथम उद्योतः स्वेच्छाकेसरिणः स्वच्छायायासितेन्दवः त्रायन्ताम्बो मधुरिपोः प्रपन्नार्तिच्छिदो नखाः काव्यस्यात्मा ध्वनिरिति बुधैर्यः समं नातपूर्वस्तस्याभावं जगदुरपरे भक्तमाहुस्तमन्ये केचिद्वाचं स्थितमविषये तत्त्वमुचुस्तदीयम् तेन भ्रूमः सरदयमनः प्रीतये तत्स्वरूपम् बुधैः काव्यतत्त्वविद्भिः काव्यस्य आत्मा ध्वनिरिति संज्ञितः परम्परया यः समाम्नातपूर्वः सम्यक् आसमन्तात् प्रकटितः तस्य सहृदयजनमनः प्रकाशमानस्याप्यभावमन्ये जगदुः तदभाववादीनां च अमी विकल्पाः सम्भवन्ति। तत्र केचिदाचक्षीरन् शब्दार्थशरीरं तावत् काव्यम् तत्र च शब्दगताश्चारुत्वहेतवोऽनुप्रासादयः प्रसिद्धा एव अर्थगताश्चोपमादयः वर्णसङ्घटनाधर्माश्च ये माधुर्यादयस्तेऽपि प्रतीयन्ते तदनतिरिक्तवृत्तयोऽपि याः कैश्चिदुपनागरिकाद्याः प्रकाशिताः ता अपि गताः श्रवणगोचरम् रीतयश्च वैदर्भी प्रभृतयः तद्व्यतिरिक्तः कोऽयं ध्वनिर्नामेति अन्ये ब्रूयुः नास्त्येव ध्वनिः प्रसिद्धप्रस्थानव्यतिरेकिणः काव्यप्रकारस्य काव्यत्वहानेः हृदयाह्लादिशब्दार्थमयत्वमेव काव्यलक्षणम् न चोक्तप्रस्थानातिरेकिणो मार्गस्य तत्सम्भवति न च तत्समयान्तःपातिनः सहृदयान् कांश्चित् परिकल्प्य तत्प्रसिद्ध्या ध्वनौ काव्यव्यपदेशः प्रवर्तितोऽपि सकलविद्वन्मनोग्राहितामवलम्बते पुनरपरे तस्याभावमन्यथा कथयेयुः न सम्भवत्येव ध्वनिर्नामापूर्वः कश्चित् कामनीयकमनतिवर्तमानस्य तस्योक्तेष्वेव चारुत्वहेतुष्वन्तरभावात् तेषामन्यतमस्यैव वा अपूर्वसमाख्यामात्रकरणे यत्किञ्चन कथनं स्यात् किञ्च वाग्विकल्पानामानन्त्यात् सम्भवत्यपि वा कस्मिंश्चित् काव्यलक्षणविधायिभिः प्रसिद्धैरप्रदर्शिते प्रकारलेशे ध्वनिरिति यदेतदलीकसहृदयत्वभावनामुकुलितलोचनैर्नृत्यते तत्र हेतुं न विद्मः सहस्रशो हि महात्मभिरन्यैरलङ्कारप्रकाराः प्रकाशिताः प्रकाश्यन्ते च न च तेषामेषा दशा श्रूयते तस्मात् प्रवादमात्रं ध्वनेः न त्वस्य क्षोदक्षमं तत्त्वं किञ्चिदपि प्रकाशयितुं शक्यम् तथा चन्येन कृत एवात्र श्लोकः यस्मिन्नास्ति न वस्तु किञ्चन मनः प्रह्लादिसालङ्कृति व्युत्पन्नैरचितं न चैव वचनैर्वक्रोक्तिशून्यं च यत् काव्यं तद्ध्वनिना समन्वितमिति प्रीत्या प्रशंसञ्जडो नो विद्मोऽभिदधाति किं सुमतिना पृष्टः स्वरूपं ध्वनेः भक्तमाहुस्तमन्ये अन्ये तं ध्वनिसंगीतं काव्यात्मानं गुणवृत्तिरित्याहुः यद्यपि च ध्वनिशब्दसंकीर्तनेन काव्यलक्षणविधायिभिर्
गुणवृत्तिरन्यो वा न कश्चित् प्रकारः प्रकाशितः। तथापि अमुख्यवृत्त्या काव्येषु व्यवहारं दर्शयता ध्वनिमार्गो मनाक् स्पृष्टोऽपि न लक्षित इति परिकल्प्य एवमुक्तं भाक्तमाहुस्तमन्ये इति। केचित् पुनर्लक्षणकरणशालीन बुद्धयो ध्वनेस्तत्त्वं गिरामगोचरं सहृदयसंवेद्यमेव समाख्यातवन्तः। तेनैवं विधासु विमतिषु स्थितासु सहृदयमनः प्रीतये तत्स्वरूपं ब्रूमः। तस्य हि ध्वनेः स्वरूपं सकलसत्कविकाव्योपनिषद्भूतम् अतिरमणीयम् अणीयसीभिरपि चिरन्तनकाव्यलक्षणविधायिनां बुद्धिभिरनुन्मीलितपूर्वम् अथ च रामायणमहाभारतप्रभृतीनि लक्ष्ये सर्वत्र प्रसिद्धव्यवहारं लक्षयतां सहृदयानामानन्दो मनसि लभतां प्रतिष्ठाम् इति प्रकाश्यते। तत्र ध्वनिरेव लक्षयितुमारब्धस्य भूमिकां रचयितुमिदमुच्यते। योऽर्थः सहृदयश्लाघ्यः काव्यात्मेति व्यवस्थितः वाच्य प्रतीयमानाख्यौ तस्य भेदावुभौ स्मृतौ। काव्यस्य हि ललितोचितसन्निवेशचारुणः शरीरस्यैवात्मा साररूपतया स्थितः सहृदयश्लाघ्यो योऽर्थस्तस्य वाच्यः प्रतीयमानश्च इति द्वौ भेदौ। तत्र वाच्यः प्रसिद्धो यः प्रकारैरुपमादिभिः बहुधा व्याकृतः सोऽन्यैः ततो नेह प्रतन्यते। अन्यैः काव्यलक्ष्मविधायिभिः केवलमनुद्यते पुनर्यथोपयोगम्। प्रतीयमानं पुनरन्यदेव वस्त्वस्ति वाणीषु महाकवीनां यत्तत्प्रसिद्धावयवातिरिक्तं विभाति लावण्यमिवाङ्गनासु। प्रतीयमानं पुनरन्यदेव वाच्यात् वस्त्वस्ति वाणीषु महाकवीनां यत्तत् सहृदयसुप्रसिद्धं प्रसिद्धेभ्योऽलङ्कृतेभ्यः प्रतीतेभ्यो वावयवेभ्यो व्यतिरिक्तत्वेन प्रकाशते लावण्यमिवाङ्गनासु। यथा हि अङ्गनासु लावण्यं पृथङ् निर्वर्ण्यमानं निखिलावयवव्यतिरेकि किमप्यन्यदेव सहृदयलोचनामृतं तत्त्वान्तरं तद्वदेव सोऽर्थः। सह्यर्थो वाच्यसामर्थ्याक्षिप्तं वस्तुमात्रम् अलङ्काररसादयश्चेत्यनेकप्रभेदप्रभिन्नो दर्शयिष्यते। सर्वेषु च तेषु प्रकारेषु तस्य वाच्यादन्यत्वं यथा हि आद्यस्तावत्प्रभेदो वाच्याद्दूरं विभेदवान् स हि कदाचित् वाच्ये विधिरूपे प्रतिषेधरूपः। यथा भ्रमधार्मिकविस्रब्धः स शुनकोद्यमारितस्तेन गोदानदी गच्छ कुञ्जवासिना दृप्तसिंहेन। क्वचिद् वाच्ये प्रतिषेधरूपे विधिरूपो यथा श्वश्रूरत्र निमज्जति अत्राहं दिवसकं प्रलोकय मा पथिकरात्र्यन्धक शय्यायां मम निमङ्क्षसि। क्वचित् वाच्ये विधिरूपे अनुभयरूपो यथा व्रज ममैवैकस्या भवन्तु निःश्वासरोदितव्यानि मा तवापि तया विना दाक्षिण्यहतस्य जनिषत। क्वचित् वाच्ये प्रतिषेधरूपे अनुभयरूपो यथा प्रार्थये तावत् प्रसीद निवर्तस्व मुखशशिज्योत्स्ना विलुप्ततमो निवहे
अभिसारिकाणां विघ्नं करोष्यन्यासामपि हताशे। क्वचित् वाच्यात् विभिन्न विषयत्वेन व्यवस्थापितो यथा कस्य वा न भवति रोषो दृष्ट्वा प्रियायाः सवर्णमधरम् सभ्रमरपद्माग्रायिणी वारितवामे सहस्वेदानीम्। अन्ये चैवं प्रकारा वाच्याद्विभेदिनः प्रतीयमानभेदाः सम्भवन्ति तेषां दिङ्मात्रमेतत् प्रदर्शितम्। द्वितीयोऽपि प्रभेदो वाच्याद्विभिन्नः स प्रपञ्चमग्रे दर्शयिष्यते। तृतीयस्तु रसादिलक्षणः प्रभेदो वाच्यसामर्थ्याक्षिप्तः प्रकाशते न तु साक्षात् शब्दव्यापार विषय इति वाच्याद्विभिन्न एव। तथा हि वाच्यत्वं तस्य स्वशब्दनिवेदितत्वेन वा स्यात् विभावादिप्रतिपादनमुखेन वा। पूर्वस्मिन् पक्षे स्वशब्दनिवेदितत्वाभावे रसादीनामप्रतीतिप्रसङ्गः न च सर्वत्र तेषां स्वशब्दनिवेदितत्वम् यत्राप्यस्ति तत्रापि विशिष्टविभावादिप्रतिपादनमुखेनैव येषां प्रतीतिः। स्वशब्देन सा केवलमनुद्यते न तु तत्कृता विषयान्तरे तथा तस्या अदर्शनात्। न हि केवल शृंगारादि शब्दमात्र भाजी विभावादि प्रतिपादन रहिते काव्ये मनागपि रसवत्व प्रतीतिरस्ति। यतश्च स्वाभिधानमन्तरेण केवलेभ्योऽपि विभावादिभ्यो विशिष्टेभ्यो रसादीनां प्रतीतिः केवलाच्च स्वाभिधानादप्रतीतिः तस्मादन्वय व्यतिरेकाभ्यामभिधेय सामर्थ्यक्षिप्तत्वमेव रसादीनाम् न त्वभिधेयत्वं कथञ्चित् इति तृतीयोऽपि प्रभेदो वाच्यात् विभिन्न एव इति स्थितम्। वाच्येन त्वस्य सहैव प्रतीतिरग्रे दर्शयिष्यते। काव्यस्यात्मा स एवार्थस्तथा चादि कवे पुराः क्रौञ्चद्वन्द्ववियोगोत्थः शोकः श्लोकत्वमागतः। विविध वाच्यवाचक रचना प्रपञ्चचारुणः काव्यस्य स एवार्थः सारभूतः। तथा चादि कवेर्वाल्मीकेर्निहत सहचरी विरह कातर क्रौञ्चाक्रन्द जनितः शोक एव श्लोकतया परिणतः। मा निषाद प्रतिष्ठं त्वमगमः शाश्वतीः समाः यत्क्रौञ्च मिथुनादेकमवधीः काममोहितम्। शोको हि करुणरसस्थायी भावः प्रतीयमानस्य चान्यभेददर्शनेऽपि रसभावमुखेनैवोपलक्षणं प्राधान्यात्। सरस्वती स्वादु तदर्थवस्तु निष्यन्दमाना महतां कवीनाम् अलोकसामान्यमभिव्यनक्ति परिस्फुरन्तं प्रतिभाविशेषम्। तत् वस्तुतत्त्वं निष्यन्दमाना महतां कवीनां भारती अलोकसामान्यं प्रतिभाविशेषं परिस्फुरन्तम् अभिव्यनक्ति। येनास्मिन्ननति विचित्र कवि परंपरा वाहिनी संसारे कालिदास प्रभृतयो द्वित्राः पंचशा वा महाकवय इति गण्यन्ते। इदं चापरं प्रतीयमानस्यार्थस्य सद्भाव साधनं प्रमाणम्। शब्दार्थ शासन ज्ञान
मात्रेणैव न वेद्यते वेद्यते स तु काव्यार्थ तत्त्वज्ञैरेव केवलम् सोऽर्थो यस्मात् केवलं काव्यार्थ तत्त्वज्ञैरेव ज्ञायते यदि च वाच्यरूप एवासावर्थः स्यात् तत् वाच्यवाचक स्वरूप परिज्ञानादेव तत्प्रतीतिः स्यात् अथ च वाच्यवाचक लक्षण मात्र कृत श्रमाणां काव्य तत्वार्थ भावना विमुखानां स्वरश्रुत्यादि लक्षणामिवा प्रगीतानां गान्धर्व लक्षण विदामगोचर एवासावर्थः एवं वाच्य व्यतिरेकिणो व्यङ्ग्यस्य सद्भावं प्रतिपाद्य प्राधान्यं तस्यैव इति दर्शयति सोऽर्थस्तद्व्यक्ति सामर्थ्य योगी शब्दश्च कश्चन यत्नतः प्रत्यभिज्ञेयौ तौ शब्दार्थौ महाकवेः स व्यङ्ग्योऽर्थस्तद्व्यक्ति सामर्थ्य योगी शब्दश्च कश्चन न शब्दमात्रं तावेव शब्दार्थौ महाकवेः प्रत्यभिज्ञेयौ व्यङ्ग्यव्यञ्जकाभ्यामेव सुप्रयुक्ताभ्यां महाकवित्वलाभो महाकवीनां न वाच्यवाचकरचना मात्रेण इदानीं व्यङ्ग्यव्यञ्जकयोः प्राधान्येऽपि यत् वाच्यवाचकावेव प्रथममुपाददते कवयस्तदपि युक्तमेव इत्याह आलोकार्थी यथा दीप शिखायां यत्नवञ्चनः तदुपायतया तद्वदर्थे वाच्ये तदादृतः यथा ह्यालोकार्थी सन्नपि दीपशिखायां यत्नवाञ्जनो भवति तदुपायतया न हि दीपशिखामन्तरेणालोकः सम्भवात् तद्वत् व्यङ्ग्यमर्थं प्रत्यादृतो जनो वाच्येऽर्थे यत्नवान् भवति अनेन प्रतिपादकस्य कवेर्व्यङ्ग्यमर्थं प्रति व्यापारो दर्शितः प्रतिपाद्यस्यापि तं दर्शयितुमाह यथा पदार्थद्वारेण वाक्यार्थः सम्प्रतीयते वाच्यार्थपूर्विका तद्वत् प्रतिपत्तस्य वस्तुनः यथा हि पदार्थद्वारेण वाक्यार्थावगमस्तथा वाच्यार्थप्रतीतिपूर्विका व्यङ्ग्यस्यार्थस्य प्रतिपत्तिः इदानीं वाच्यार्थप्रतीतिपूर्वकत्वेऽपि तत्प्रतीतेः व्यङ्ग्यस्यार्थस्य प्राधान्यं यथा न विलुप्येत तथा दर्शयति स्वसामर्थ्यवशेनैव वाक्यार्थं प्रथयन्नपि यथा व्यापारनिष्पत्तौ पदार्थो न विभव्यते यथा स्वसामर्थ्यवशेनैव वाक्यार्थं प्रकाशयन्नपि पदार्थो व्यापारनिष्पत्तौ न भाव्यते विभक्ततया तद्वत् सचेतसां सोऽर्थो वाच्यार्थविमुखात्मनां बुद्धौ तत्त्वार्थदर्शिन्यां झटित्येवावभासते एवं वाच्य व्यतिरेकिणो व्यङ्ग्यस्यार्थस्य सद्भावं प्रतिपाद्य प्रकृत उपयोजयन्नाह यत्रार्थः शब्दो वा तमर्थमुपसर्जनीकृतस्वार्थो व्यङ्क्तः काव्यविशेषः सध्वनिरिति सूरिभिः कथितः यत्रार्थो वाच्यविशेषः वाचकविशेषः शब्दो वा तमर्थं व्यङ्क्तः स काव्यविशेषो ध्वनिरिति अनेन वाच्यवाचकचारुत्वहेतुभ्यः उपमादिभ्योऽनुप्रासादिभ्यश्च विभक्त एव ध्वनेर्विषय इति दर्शितम् यदप्युक्तं प्रसिद्धप्रस्थानातिरेकिणो मार्गस्य
काव्यत्वहानिर्ध्वनिर्नास्ति इति तदप्ययुक्तम् यतो लक्षणकृतामेव स केवलं न प्रसिद्धः लक्ष्ये तु परीक्षमाणे स एव सहृदय हृदयाह्लादकारी काव्यतत्त्वम् ततोऽन्यत् चित्रमेव इत्यग्रे दर्शयिष्यामः। यदप्युक्तं कामनीयकमनतिवर्तमानस्य तस्योक्त अलङ्कारादिप्रकारेष्वन्तर्भाव इति तदपि असमीचीनं वाच्यवाचकमात्राश्रयिणि प्रस्थाने व्यङ्ग्यव्यञ्जकसमाश्रयेण व्यवस्थितस्य ध्वनेः कथमन्तर्भावः। वाच्यवाचकचारुत्वहेतवो हि तस्याङ्गभूताः सत्त्वङ्गिरूप एव इति प्रतिपादयिष्यमाणत्वात् परिकरश्लोकाश्चात्र व्यङ्ग्यव्यञ्जकसम्बन्ध निबन्धनतया ध्वनेः वाच्यवाचकचारुत्व हेत्वन्तः पतिता कुतः। ननु यत्र प्रतीयमानस्यार्थस्य वैशद्येनाप्रतीतिः स नाम माभूध्वनेर्विषयः। यत्र तु प्रतीतिरस्ति यथा समासोक्त्याक्षेपानुक्तनिमित्त विशेषोक्ति पर्यायोक्ति अपनुति दीपक संकरालंकारादौ तत्र ध्वनेरन्तर्भावो भविष्यति इत्यादि निराकर्तुमभिहितम् उपसर्जनीकृतस्वार्थौ इति। अर्थो गुणीकृतात्मा गुणीकृताभिधेयः शब्दो वा यत्रार्थान्तरमभिव्यनक्ति स ध्वनिरिति। तेषु कथं तस्यान्तर्भावः। व्यङ्ग्यप्राधान्ये हि ध्वनिः न च एतत् समासोक्त्यादिष्वस्ति। समासोक्तौ तावत् उपोढरागेण विलोलतारकम् तथा गृहीतं शशिना निशामुखम् यथा समस्तं तिमिरांशुकं तया पुरोऽपि रागात् गलितं न लक्षितम् इत्यादौ व्यङ्ग्येनानुगतं वाच्यमेव प्राधान्येन प्रतीयते। समारोपित नायिका नायक व्यवहारयोर्निशा शशिनोरेव वाक्यार्थत्वात् आक्षेपेऽपि व्यङ्ग्यविशेषाक्षेपिणोऽपि वाच्यस्यैव चारुत्वं प्राधान्येन वाक्यार्थ आक्षेपोक्ति सामर्थ्यादेव ज्ञायते। तथा हि तत्र शब्दोपारूढो विशेषाभिधानेच्छया प्रतिषेधरूपो य आक्षेप स एव व्यङ्ग्यविशेषमाक्षिपन् मुख्यं काव्यशरीरम्। चारुत्वोत्कर्षनिबन्धना हि वाच्यव्यङ्ग्ययोः प्राधान्यविवक्षा यथा अनुरागवती सन्ध्या दिवसस्तत्पुरःसरः अहो दैवगतिः कीदृक् तथापि न समागमः। अत्र सत्यामपि व्यङ्ग्यप्रतीतौ वाच्यस्यैव चारुत्वमुत्कर्षवत् इति तस्यैव प्राधान्यविवक्षा। यथा च दीपकापन्नुत्यादौ व्यङ्ग्यत्वेनोपमायाः प्रतीतावपि प्राधान्येनाविवक्षितत्वान्नतया व्यपदेशस्तद्वदत्रापि द्रष्टव्यम्। अनुक्तनिमित्तायामपि विशेषोक्तौ आहुतोऽपि सहायैरोमित्युक्त्वा विमुक्तनिद्रोऽपि गन्तुमनापि पथिकः संकोचं नैव शिथिलयति इत्यादौ व्यङ्ग्यस्य प्रकरणसामर्थ्यात् प्रतीतिमात्रम् न तु तत् प्रतीतिनिमित्ता काचित् चारुत्वनिष्पत्तिरिति न प्राधान्यम्।
पर्यायोक्तेऽपि यदि प्राधान्येन व्यङ्ग्यत्वं तद्भवतु नाम तस्य ध्वनौ अन्तर्भावः न तु ध्वनिस्तत्रान्तर्भावः तस्य महाविषयत्वेनाङ्गित्वेन च प्रतिपादयिष्यमाणत्वात् न पुनः पर्यायोक्ते भामहोदाहृतसदृशे व्यङ्ग्यस्यैव प्राधान्यम् वाच्यस्य तत्रोपसर्जनीभावेनाविवक्षितत्वात् अपनुति दीपकयोः पुनर्वाच्यस्य प्राधान्यं व्यङ्ग्यस्य चानुयायित्वं प्रसिद्धमेव। संकरालंकारेऽपि यदालंकारोऽलंकारान्तरच्छायामनुगृह्णाति तदा व्यङ्ग्यस्य प्राधान्येन विवक्षितत्वान्न ध्वनिविषयत्वम् अलंकारद्वय संभावनायां तु वाच्यव्यङ्ग्ययोः समं प्राधान्यम् अथ वाच्योपसर्जनीभावेन व्यङ्ग्यस्य तत्रावस्थानं तदा सोऽपि ध्वनिविषयोऽस्तु न तु स एव ध्वनिरिति वक्तुं शक्यम्। पर्यायोक्तनिर्दिष्टन्यायात् अपि च संकरालंकारेऽपि न क्वचित् संकरोक्तिरेव ध्वनिसंभावनां निराकरोति। अप्रस्तुतप्रशंसायामपि यदा सामान्यविशेषभावान्निमित्तिभावात् वाभिधीयमानस्य प्रस्तुतस्य प्रतीयमानेन प्रस्तुतेनाभिसम्बन्धस्तदा अभिधीयमान प्रतीयमानयोः सममेव प्राधान्यम्। यदा तावत् सामान्यस्य प्रस्तुतस्य अभिधीयमानस्य प्राकरणिकेन विशेषेण प्रतीयमानेन सम्बन्धस्तदा विशेषप्रतीतौ सत्यामपि प्राधान्येन तत्सामान्येनाविनाभावात् सामान्यस्यापि प्राधान्यम्। यदापि विशेषस्य सामान्यनिष्ठत्वं तदापि सामान्यस्य प्राधान्ये सामान्ये सर्वविशेषाणामन्तर्भावात् विशेषस्यापि प्राधान्यम्। निमित्तनिमित्तिभावे चायमेव न्यायः। यदा तु सारूप्यमात्र वशेन प्रस्तुतप्रशंसायामप्रकृतप्रकृतयोः सम्बन्धस्तदाप्यप्रस्तुतस्य स्वरूपस्याभिधीयमानस्य प्राधान्येन विवक्षायां ध्वनावेवान्तपातः इतरथा त्वलङ्कारान्तरमेव। दयमत्र संक्षेपः। व्यङ्ग्यस्य यत्र प्राधान्यं वाच्यमात्रानुयायिनः समासोक्त्यादयस्तत्र वाच्यालङ्कृतयः स्फुटाः। व्यङ्ग्यस्य प्रतिभामात्रे वाच्यार्थानुगमेऽपि वा न ध्वनिर्यत्र वा तस्य प्राधान्यं न प्रतीयते। तत्परावेव शब्दार्थौ यत्र व्यङ्ग्यं प्रतिष्ठितौ ध्वनेः स एव विषयो मन्तव्यः संकरोज्झितः। तस्मान्न ध्वनेरन्तर्भावः इतश्च नान्तर्भावः यतः काव्यविशेषोऽङ्गी ध्वनिरिति कथितः तस्य पुनरङ्गानि अलङ्कारा गुणा वृत्तयश्चेति प्रतिपादयिष्यन्ते। न चावयव एव पृथग्भूतोऽवयवीति प्रसिद्धः। अपृथग्भावे तु तदङ्गत्वं तस्य न तु तत्त्वमेव। यत्रापि तत्त्वं तत्रापि ध्वनिर्महाविषयत्वान्न तन्निष्ठत्वमेव सूरिभिः कथितः इति विद्वदुपज्ञेयमुक्तिः न तु यथा कथञ्चित् प्रवृत्तेति प्रतिपाद्यते। प्रथमे हि विद्वांसो वैयाकरणाः व्याकरणमूलत्वात् सर्वविद्यानां ते च श्रूयमाणेषु वर्णेषु ध्वनिरिति व्यवहरन्ति।
तथैवान्यैस्तन्मतानुसारिभिः सूरिभिः काव्यतत्त्वार्थदर्शिभिर्वाच्यवाचकसम्मिश्रः शब्दात्मा काव्यमिति व्यपदेश्यो व्यञ्जकत्वसाम्यात् ध्वनिरित्युक्तः। न चैवं विधस्य ध्वनिर्वक्ष्यमाण प्रभेद तद्भेदसंकलनया महाविषयस्य यत् प्रकाशनं तदप्रसिद्धालंकार विशेष मात्र प्रतिपादनेन तुल्यमिति तद्भावितचेतसां युक्त एव संरम्भः। न च तेषु कथञ्चिदीर्षया कलुषितशेमुषिकत्वमाविष्करणीयम्। तदेवं ध्वनिस्तावदभाववादिनः प्रत्युक्ताः। अस्ति ध्वनिः स चासाविवक्षितवाच्यो विवक्षितान्यपरवाच्यश्चेति द्विविधः सामान्येन। तत्राद्यस्योदाहरणम् सुवर्णपुष्पां पृथिवीं चिन्वन्ति पुरुषास्त्रयः शूरश्च कृतविद्यश्च यश्च जानाति सेवितुम्। द्वितीयस्यापि शिखरिण क्वनु नाम कियच्चिरं किमभिधानमसावकरुत्तपः तरुणि येन तवाधरपाटलं दशति बिम्बफलं शुकशावकः। यदप्युक्तं भक्तिर्ध्वनिरिति तत्प्रति समाधीयते। भक्त्या बिभर्ति नैकत्वं रूपभेदादयं ध्वनिः। अयमुक्तप्रकारो ध्वनिर्भक्त्या नैकत्वं बिभर्ति भिन्नरूपत्वात्। वाच्यव्यतिरिक्तस्यार्थस्य वाच्यवाचकाभ्यां तात्पर्येण प्रकाशनं यत्र व्यङ्ग्यप्राधान्ये स ध्वनिः। उपचारमात्रं तु भक्तिः मा चैतत् स्यात् भक्तिर्लक्षणं ध्वनेरित्याह। अतिव्याप्तेरथाव्याप्तेर्न चासौ लक्ष्यते तया नैवं भक्त्या ध्वनिर्लक्ष्यते। कथम् अतिव्याप्तेरव्याप्तेश्च तत्रातिव्याप्तिर्ध्वनिर्व्यतिरिक्तेऽपि विषये भक्तेः संभवात्। यत्र हि व्यङ्ग्यकृतं महत् सौष्ठवं नास्ति तत्राप्युपचरितशब्दवृत्त्या प्रसिद्ध्यनुरोध प्रवर्तितव्यवहारा कवयो दृश्यन्ते। यथा परिम्लानं पीनस्तनजगनसङ्घादुभयतस्तनोर्मध्यस्यन्तः परिमिलनमप्राप्य हरितम् इदं व्यस्तन्यासं श्लथभुजलताक्षेपवलनैः कृशाङ्ग्यः सन्तापं वदति विसिनीपत्रशयनम्। तथा शतकृत्वोऽवरुध्यते सहस्रकृत्वश्चुम्ब्यते विरम्य पुनारम्यते प्रियो जनो नास्ति पुनरुक्तम्। तथा कुपिताः प्रसन्नाः अवरुदितवदना विहसन्त्यः यथा गृहीतास्तथा हृदयं हरन्ति स्वैरिण्यो महिलाः। तथा भार्यायाः प्रहारो नवलतया दत्तः प्रियेण स्तनपृष्ठे मृदुकोऽपि दुस्सह इव जातो हृदये सपत्नीनाम्। तथा परार्थे यः पीडामनुभवति भङ्गेऽपि मधुरो यदीयः सर्वेषामिह खलु विकारोऽप्यभिमतः न सम्प्राप्तो वृद्धिं यदि स भृशमक्षेत्रपतितः किमिक्षोर्दोषोऽसौ न पुनरगुणाया मरुभुवः। इत्यत्र
इक्षुपक्षे अनुभवति शब्दः न चैवं विधः कदाचिदपि ध्वनेर्विषयः यतः उक्त्यन्तरेणाशक्यं यत् तच्चारुत्वं प्रकाशयन् शब्दो व्यञ्जकतां बिभ्रत् ध्वन्युक्तेर्विषयी भवेत्। अत्र चोदाहृते विषये नोक्त्यन्तराशक्यचारुत्वव्यक्तिहेतुः शब्दः किञ्च रूढा ये विषयेऽन्यत्र शब्दाः स्वविषयादपि लावण्याद्यः प्रयुक्तास्ते न भवन्ति पदं ध्वनेः तेषु च उपचरितशब्दवृत्तिरस्तीति तथाविधे च विषये क्वचित् सम्भवन्नपि ध्वनिव्यवहारः प्रकारान्तरेण प्रवर्तते न तथाविध शब्दमुखेन अपि च मुख्यां वृत्तिं परित्यज्य गुणवृत्त्यार्थदर्शनं यदुद्दिश्य फलं तत्र शब्दो नैव स्खलद्गतिः तत्र हि चारुत्वातिशय विशिष्टार्थ प्रकाशन लक्षणे प्रयोजने कर्तव्ये यदि शब्दस्य मुख्यतया तदा तस्य प्रयोगे दुष्टतैव स्यात् न चैवम् तस्मात् वाचकत्वाश्रयेणैव गुणवृत्तिर्व्यवस्थिता व्यञ्जकत्वैकमूलस्य ध्वनिः स्याल्लक्षणं कथम् तस्मादन्योध्वनिरन्या च गुणवृत्तिः अव्याप्तिरप्यस्य लक्षणस्य न हि ध्वनिप्रभेदो विवक्षितान्यपरवाच्यलक्षणः अन्ये च बहवः प्रकारा भक्त्या व्याप्यन्त तस्मात् भक्तिरलक्षणम् कस्यचित् ध्वनिभेदस्य सा तु स्यादुपलक्षणम् सा पुनर्भक्तिर्वक्ष्यमाणप्रभेदमध्यादन्यतमस्य भेदस्य यदि नाम उपलक्षणतया सम्भाव्येत यदि च गुणवृत्त्यैव ध्वनिर्लक्ष्यत इत्युच्यते तदभिधा व्यापारेण तदितरोऽलङ्कारवर्गः समग्र एव लक्ष्यत इति प्रत्येकमलङ्काराणां लक्षणकरणवैयर्थ्यप्रसङ्गः किञ्च लक्षणेन्यैः कृते चास्य पक्षसंसिद्धिरेव नः कृतेऽपि वा पूर्वमेवान्यैर्ध्वनिलक्षणे पक्षसंसिद्धिरेव नः यस्मात् ध्वनिरस्तीति नः पक्षः स च प्रागेव संसिद्धः इति अयत्नसम्पन्नसमीहितार्थाः संवृत्ताः स्मः येऽपि सहृदयसंवेद्यम् अनाख्येयमेव ध्वनेरात्मानम् आम्नाशिषुस्तेऽपि न परीक्षवादिनः यत उक्तया नित्या वक्ष्यमाणया च ध्वनेः सामान्यविशेषलक्षणे प्रतिपादितेऽपि यद्यनाख्येयत्वं तत् सर्वेषामेव वस्तूनां तत्प्रसक्तम् यदि पुनर्ध्वनेरतिशयोक्त्यानया काव्यान्तरातिशायितैः स्वरूपम् आख्यायते तत्तेऽपि युक्ताभिधायिना एव इति राजानकानन्दवर्धनाचार्य विरचिते ध्वन्यालोके प्रथम उद्योत। नमो नमः।